इदानीं यथा अहम् इष्टवान् तथा जायते। अस्तु, सर्वेभ्यो नमांसि। सर्वेषां स्वागतम्। अत्र विषयः अस्ति संस्कृत विकिपीडिया यूट्यूब च इत्यनयोः प्रयोगः। तर्हि अतीव नाम आवश्यकः अस्मिन् युगे एष विषयः, विशेषतः शिक्षाशास्त्रिविद्यार्थिनां कृते। भवन्तः जानन्ति एव यत् संस्कृतभाषायाः कृते प्रसिद्धमस्ति यत् एषा भाषा सङ्गणकयन्त्राय अत्यन्तम् उपयुक्ता अस्ति। तत् सङ्गणकयन्त्रमपि सर्वत्र उपयुक्तमस्ति, सर्वत्र योग्यमस्ति, सर्वत्र गुणवत्तावर्धकमस्ति। अतः कश्चन अभिनिवेशः सङ्गणकद्वारा संस्कृतशिक्षणेपि इदानीं क्रियमाणः अस्ति। अपि च सङ्गणकनिमित्तं तु संस्कृतेन किञ्चित् क्रियते एव, तत्तु विषयान्तरं भविष्यति, कदाचित् अन्यथा चर्चा भवेत्। अद्य वयं सङ्गणकद्वारा संस्कृतशिक्षणं कथं स्यात्, सङ्गणकभाषायै सङ्गणकयन्त्रं कथं योग्यं भवेत्, कथम् उपयुक्तं भवेत्, तद्विषये वयम् इदानीं चर्चमानाः स्मः। यथा भवन्तः जानन्ति यत् संस्कृत विकिपीडिया इति किमपि तादृशः मञ्चः अस्ति यद्वारा वयं संस्कृते संस्कृतभाषया च किं किं जायमानमस्ति तद्विषये ज्ञातुं शक्नुमः। भवन्तः जानन्ति एव यत् संस्कृत विकिपीडिया इत्यस्य लोगो कीदृशं भवति। एकं तत्र गोलकं भवति, यद्धि अर्धनिर्मितम् अस्ति। तत्र खण्डेषु कतिचन अक्षराणि भवन्ति। तर्हि इमानि कानि अक्षराणि, कीदृशानि इमानि अक्षराणि, एभिः अक्षरैः किं प्रयोजनं, तत्सर्वं किञ्चित् भूमिकायाम् उच्यते। अपि च भवन्तः जानन्ति एव यत् कुत्रापि यदि अनुसन्धानं करणीयं, ज्ञानं प्राप्तव्यं, तर्हि सप्तानां ककाराणाम् अस्माभिः प्रयोगः क्रियते, यद्वारा वयं किमस्ति, कुत्र अस्ति, कदा, कति, कुतः, किमर्थं, कथम् इत्यादीनां प्रश्नानाम् उत्तराणि प्राप्नुमः। अत्र एतद्वारा वयं ज्ञास्यामः यत् विकिपीडिया अथवा विशेषतः संस्कृत विकिपीडिया किमस्ति। एतत् पुनरपि तस्य लोगो मया उपस्थाप्यते। अत्र भवन्तः पश्यन्ति कतिचन जनाः एकं गोलकं निर्मातुं यतन्ते। तत्र स्वस्वभाषायाः एकं चिह्नं तत्र ते स्थापयन्ति। किमनेन चेष्ट्यते? सा एषा चेष्टा अस्ति यत् सम्पूर्णेऽपि विश्वे याः भाषाः सन्ति ताः भाषाः वस्तुतः ज्ञानकुञ्जी भवन्ति। अतः कुञ्जीरूपेण एतासां वा भाषाणाम् उपयोगं कृत्वा वयं स्वस्वभाषया ज्ञानसम्पादनं कुर्मः इति भावनया एतत् लोगो रचितमस्ति। किमस्ति विकिपीडिया इति चेत्, विकिपीडिया कश्चन स्वतन्त्रः विश्वकोशः यश्च बहुभिः उपयोक्तृभिः सम्मिल्य संरच्यते। अयं विकि नामकेन तन्त्रांशेन निर्मितं जालपुटं यच्च सामूहिक संपादनाय सुकरं विद्यते। विकिपीडियायाः परिष्कारः बहुभिः जनैः नैरन्तर्येण क्रियमाणः वर्तते। एतानि सर्वाणि अपि परिवर्तनानि लेखस्य इतिहासे नूतनपरिवर्तनेषु च द्रष्टुं शक्यानि। किं नास्ति विकिपीडिया? विकिपीडिया किमपि अभिलेखागारं नास्ति यत्र कविताः अथवा साहित्यिकरचनाः समुपलब्धाः स्युः। अतः लिटरेरी वर्क निमित्तं विकिपीडिया नास्ति। विकिपीडिया अस्ति लेखानां कृते, आलेखानां कृते, शोधलेखानां कृते अथवा ऐतिहासिक तथ्यानाम् उपस्थापनाय विकिपीडिया इत्यस्य प्रयोगः क्रियते। लक्ष्यं किमस्ति? एषः जिमी वाल्स् महोदय अस्ति, यः विकिपीडिया फाउंडर अस्ति। एतस्य विचारेषु, एतस्य गणे एतत् चिन्तितं यत् एकम् एतादृशं प्लेटफॉर्म स्यात् यत्र सर्वोऽपि मानवः सर्वेषां कृते ज्ञानसम्पादनं कुर्यात्। एतेषां शब्देषु, imagine a world in which every single person on the planet is given free access to the sum of all human knowledge. That's what we are doing. अर्थात एकस्य तादृशस्य संसारस्य कल्पना स्यात् यत्र तस्मिन् ग्रहगोलके विद्यमानं प्रत्येकं मानवं
अन्ये सर्वेपि मानवाः मानवीय ज्ञानस्य समष्टियोगं प्रति निःशुल्कं नयेयुः। वयम् एतदेव कुर्वन्तः स्मः इति एतेषां वचनमस्ति। कुत्र गन्तव्यमस्ति विकिपीडिया इत्यस्य लक्ष्यं किं, गन्तव्यं कुत्र, तद्य अस्ति यासां भाषाणां 10 लक्षाधिक प्रयोक्तारः सन्ति, तासु भाषासु, नाम गणना कृता अस्ति, 77,300 भाषाः सन्ति, तासु भाषासु प्रत्येकं भाषायां विविध विषय संबद्धाः 2.5 लेखाः उपस्थापनीयाः। अर्थात सर्वासु अपि भाषासु यासु तत्र प्रयोक्तारः, यासां वा प्रयोक्तारः सन्ति आधिक्येन, तासु सर्वासु अपि भाषासु तत्र 2.5 लक्ष लेखाः स्युः। अपि च कदा आरभ्य किमस्ति तद्विषयेपि अस्माभिः ज्ञातव्यं यत् आविश्वेऽस्मिन् यानि जालस्थानानि जनाः अधिकं पश्यन्ति तेषु विकिपीडिया जालस्य 7मं स्थानमस्ति। अत्र एतत् ज्ञातव्यं यत् विकि इति शब्दस्य कः अर्थः। विकि इति शब्दस्य हवाई लैंग्वेज अस्ति, पोलिशियन एकं लैंग्वेज अस्ति संयुक्त राज्य अमेरिका देशस्य। तत्र अर्थः भवति रैपिडली, अर्थात् त्वरितं, पीडिया अर्थात् ज्ञानं। तर्हि विकिपीडिया इत्युक्ते त्वरितं यत् ज्ञानम् अस्ति तद् विकिपीडिया इति नाम्ना ज्ञातव्यम्। विकिपीडिया कश्चन अन्तर्जालाधारितः मुक्तविश्वकोशः वर्तते। पुनश्च किमस्ति, अन्तर्जालाधारितं संस्कृतज्ञानार्जनं सुलभं कर्तुं संस्कृत विकिपीडिया अथवा विकिपीडिया निर्मीयते। तत्र एतावता 88,200 विविध भाषासु अथवा 20 भारतीय भाषासु विकिपीडिया इदानीम् उपलभ्यते। तत्र लोकप्रियता दृष्ट्या यथा मया उक्तमेव यत् 7मे क्रमे विश्वस्मिन् विश्वे विकिपीडिया पेज अस्ति, पुनश्च भारते 10मे क्रमे एतत् तिष्ठति। तर्हि विकिपीडिया इत्यत्र कस्यापि कॉपीराइट न भवति, कस्यापि कृतिस्वाम्यं न भवति। संस्कृत विकिपीडिया इत्यस्य आरम्भः कदा अभवत् तर्हि 2003 वर्षे डिसेम्बर मासे विकिपीडिया अन्तर्जालपुटस्य संस्कृत संस्करणस्य लोकार्पणं सञ्जातम्। अस्य प्रतीकचिह्ने स्वतन्त्र विश्वकोशः इति ध्येयपदम् अंकितमस्ति। अस्मिन् जालपुटे विविध विषय संबद्धाः 10,000 अपि अधिकलेखाः प्रदर्शिताः सन्ति। 10,000 अपि अधिकलेखाः प्रदर्शिताः सन्ति। अस्मिन् पुटे विकिस्रोतः, विकिसूक्तिः, विकिशब्दकोशः, मेटाविकी, विकी कॉमन्स इत्यादीनि श्रृंखलितानि अथवा लिंक्स भवन्ति, यत्र यूनिकोड संगणकीय लिपि प्रयोगेण शब्दान्वेषणं वयं कर्तुं शक्नुमः। विकिस्रोतस्सु वेदाः, उपनिषदः, पुराणानि, रामायणं, महाभारतं, कोशाः, दर्शनानि च इत्यादीनां मूलं रूट द्रष्टुं शक्नुमः, सन्दर्भं द्रष्टुं शक्नुमः। प्रायशः प्रश्नपत्रेषु आगच्छति एषा पंक्तिः कुत्रत्या। तर्हि वयं विकिपीडिया द्वारा अथवा विशेषतः विकिस्रोतस्सु वयम् एतस्य अनुसन्धानं कर्तुं शक्नुमः। प्रामाणिकतया वयं तत्र ज्ञास्यामः यदेषा पंक्तिः, एषा सूक्तिः कुत्रत्या इति। कति सौविध्यानि सन्ति इत्युक्ते बहूनि सौविध्यानि भवितुम् अर्हन्ति विकिपीडिया इत्यत्र, यथा विकिसूक्तयः, पुनश्च विकिमीडिया, विकी कॉमन्स, मेटाविकी। मेटा इत्युक्ते यत्र अधिकं डेटा भवति तत् डेटा नाम संकलनम् अथवा ग्रुप ऑफ डेटा तद् मेटा इति उच्यते। तर्हि तदपि संसारे यत्किमपि जायमानसीत् तद्विषये सूचनाः अथवा वार्ताः एतद्द्वारा प्राप्तुं शक्यन्ते। विकी शब्दकोशः, विकिशनरी एतदुच्यते, पुनश्च विकिस्रोतः, एतत् सर्वम् अत्र सौविध्यमस्ति। विकिपीडिया पेज यदि वयं पश्यामः तर्हि तत्र विशेषदिनं, पर्वविशेषः, मन्दिराणि, भारतीय शासनं, शासकीय योजनाः, शास्त्रीय लेखाः, वैज्ञानिक संस्थाः, व्यक्तयः इत्यादीनां विषये वर्णनं प्राप्यते। संस्कृत विकिपीडिया इत्यस्य मुख्यं कार्यं कुतः इत्युक्ते यथा भवन्तः जानन्ति यत् एतदेकम् एकस्य जनस्य कार्यं नास्ति, एका संस्था अपि एतादृशं महत् कार्यं कर्तुं न शक्नोति। तथापि मुख्यतया संस्कृत भारती इति या संस्था अस्ति तया एतादृशं कार्यं संस्कृत क्षेत्रे आनीतं।
तत् मुख्यं स्रोतः अद्यत्वेपि वर्तते, तथापि बहुभिः जनैः तत्र सहयोगः क्रियमाणः अस्ति। तत्र दशोत्तर 20सहस्रतमे वर्षे संस्कृतभारती इति संस्था तत्र MOU कृतवती, संस्कृतसंवर्धनप्रतिष्ठानमपि तत्र सहकारं कृतवत्। तर्हि एतद्रूपेण विकिपीडिया संस्कृतक्षेत्रे आविर्भूतम्। किमर्थम् एतद् विकिपीडिया उपयुक्तम् इत्युक्ते संस्कृतभाषायाः ज्ञानं वयम् आधुनिकपद्धत्या विश्वस्य सम्मुखं स्थापयितुं शक्नुमः इत्येतदर्थं चलद्वाण्या, चलद्गणकयन्त्रेण, लैपटॉप इत्यादि अथवा कंप्यूटर इत्यादि द्वारा वयं संस्कृतभाषायाः उत्तमान् लेखान् पठितुं शक्नुमः। स्वस्य लेखनकौशलस्य, पठनकौशलस्य च विकासं वयम् एतद्द्वारा कर्तुं शक्नुमः। पुनश्च स्वज्ञानस्य तत्र सहभागितां कारयितुम् अथवा तत् संक्रमणं कर्तुं वयम् एतस्य विकिपीडिया जालस्य उपयोगं कर्तुं शक्नुमः। बहुधा पुस्तकालयस्यापि एतस्मिन्नेव कार्ये प्रयोगः भवति, किन्तु तस्य समयः निर्धारितः भवति, किन्तु विकिपीडिया इति वयं स्वविद्यानुसारेण प्रयोक्तुं शक्नुमः। अपि च यथा भवन्तः जानन्ति यत् लैब्ररी मध्ये यत् पुस्तकं भवति तस्य एकस्मिन् समये एकः एव प्रयोक्ता भवितुमर्हति। तत्रापि नैकानि पुस्तकानि तादृशानि भवन्ति येषां तत्र प्रदानं न क्रियते पुस्तकालयाध्यक्षैः। अतः यदि विकिपीडिया द्वारा तत्र वयं अनुसन्धानं कुर्मः, अन्वेषणं कुर्मः, तत्र च ज्ञानं प्राप्नुमः, तर्हि तत्र न तु समयस्य बाध्यता अस्ति, न च एकस्य पुस्तकस्य यथा एकः एव प्रयोक्ता भवति, सिंगल यूजर इन वंस, तदपि अत्र नास्ति। कियन्तः अपि जनाः तस्मिन् एकस्मिन् एव समये तस्य उपयोगं कर्तुं शक्नुवन्ति इत्येतदपि अत्र सौविध्यमस्ति। प्रयोगः कथं स्यात्? विकिपीडिया बहूनां सहयोगेन निर्मितः कश्चन विश्वकोशः इति यथा उक्तमेव, भवान् अपि अत्र स्वीयं योगदानं कर्तुं शक्नोति। तदर्थम् इदं शिक्षणं भवतः उपकरिष्यति। लेखानां शैलीविषये, सामग्रीणां च विषये अत्र मार्गदर्शनं कर्तुम् अहं यतिष्ये। विकिपीडिया समाजस्य नीतिनियमानां विषये अपि अत्र ज्ञास्यते। एतत् वस्तुतः प्राथमिकं शिक्षणम्, इनिशियल् टीचिंग एव अस्ति। अत्र बहु किमपि वक्तुम् अस्ति, अतः कालान्तरे अथवा स्वेच्छया भवन्तः तत्र ज्ञातुं शक्ष्यन्ति। प्रयोगपृष्ठं यद्वर्तते तत्र भवन्तः अभ्यासं कर्तुं शक्नुवन्ति। तत्र दोषाः भवन्ति चेत् टेस्टिंग पेज किमपि अस्ति, तत्र भवन्तः यदि दोषानपि कुर्वन्ति तर्हि समस्या नास्ति, यथेच्छं लेखं लेखितुं शक्नुवन्ति। तर्हि तत्र भवन्तः एतस्मात् कालांशात् परं यथा समयः भवति, सौविध्यं भवति, तदानीं भवन्तः प्रयोगं कर्तुं शक्नुवन्ति। कथं, किमर्थं? विकिपीडिया मुक्त समाजस्य आधारे निःशुल्करूपेण लाभांश त्याग भावनया इत्युक्ते नॉन प्रॉफिटेबल रूपेण यत्र जनाः एको अन्यस्मिन् विश्वासं कुर्वन्ति, एको अन्यस्मिन् इति पठ्यतां, विविध भाषासु सहस्रशः स्वयंसेवी लेखकैः लोककल्याण भावनया प्रामाणिकतया च लेखाः प्रस्तूयन्ते। तत्र अन्य लेखकाः सप्रमाणं संशोधनं कर्तुं शक्नुवन्ति। येन सर्वोऽपि मानवसमाजः स्वस्वभाषायाम् उत्तमां ज्ञानसामग्रीं प्राप्नुयात्। विकिपीडिया सञ्चालने प्रायशः प्रतिमासं 25 अथवा 30 सहस्र डॉलर व्ययी भवन्ति, यस्य अधिकांशतः समाजद्वारा दानसहयोगरूपेण प्राप्यते। यदि भवतः भवत्याः पार्श्वे अन्तर्जालस्य सौविध्यमस्ति तर्हि भवान् भवती वा निःशुल्करूपेण विकिपीडिया प्रयोगं कर्तुं शक्नोति। भवान् अथवा भवती कस्मिन्नपि विषये मुक्ततया वक्तुं स्वतन्त्रा वा अस्ति, किन्तु तत् सतर्कतया करणीयं, यतोहि प्रमत्ततया एतस्य उपयोगः न स्यात्। यतोहि एतस्य मुख्यम् उद्देश्यं किमस्ति? प्रामाणिकतया ज्ञानं सर्वेषां कृते भवेत्। तर्हि तत्र प्रमादवशात् किमपि न लेखनीयम्। भवान् भवती वा विकिपीडिया इत्यस्य किमपि प्रतिलिपिं कर्तुं शक्नोति इत्यतः किमपि कॉपी कर्तुं शक्नोति। तत्र कॉपीराइट एक्ट तत्र प्रभावकं नास्ति। पुनश्च विकिपीडिया इत्यत्र संशोधनमपि कर्तुं शक्नोति, एडिटिंग भवान् भवती वा कर्तुं शक्नोति, अथवा ततः कामपि सामग्रीं प्राप्य तस्य कॉमर्शियल अथवा नॉन कॉमर्शियल, व्यावसायिक अथवा अव्यावसायिक रूपेण अपि प्रयोगं कर्तुं शक्नोति। गुणवत्ता कथमस्ति एतस्मिन्? तर्हि भवन्तः जानन्ति एव यत् ज्ञानकोशरूपेण एन्साइक्लोपीडिया ब्रिटेनिका इति प्रसिद्धमस्ति। तर्हि विकिपीडिया इत्यस्य प्रत्येकं लेखे प्रायशः 4 दोषाः भवन्ति इति एते स्वयमेव तत्र अनुसन्धानं तुलनां वा कृत्वा वदन्ति। किन्तु ब्रिटेनिका इति यत् ज्ञानकोशः अस्ति तत्रापि प्रायशः प्रत्येकं लेखे 3 दोषाः भवन्ति।
अतः तत्रापि सर्वथा दोषमुक्तता तु नास्ति एव। पुनश्च विकिपीडिया इत्यत्र किं वैशिष्ट्यमस्ति, सद्यः दोषाणां परिष्करणं भवितुमर्हति, किन्तु यत् मुद्रितमस्ति प्रकाशितमस्ति तस्य तु अग्रिमे संस्करणे एव संशोधनं सम्भवति। अतः तत्र ये दोषाः सन्ति ते सम्मार्जनीयाः सौविध्येन न भवन्ति, किन्तु अत्र कोऽपि तत्र दोषं प्राप्य तस्य संशोधनं कर्तुं शक्नोति इति गुणवत्तायाः तत्र महती चिन्ता नास्ति। कथं विश्वसनीयमस्ति, विश्वसनीयता विषये अवश्यं प्रश्नः आगच्छति। तर्हि विकिपीडिया इत्यत्र ये लेखाः सन्ति ते असम्पादिताः भवितुम् अर्हन्ति। अतः सर्वेपि लेखाः रेफरीड अथवा संदर्भिताः सन्ति इति न चिन्तनीयम्। विकिपीडिया में लिखा है तो वो एकदम सही है एवं न चिन्तनीयम्। अध्ययनाय विकिपीडिया आरंभ बिन्दुवत् स्वीकरणीयम्, अर्थात नाम स्टार्टिंग पॉइंट भवितुमर्हति। तत्र विकिपीडिया सामग्र्यां संशोधनाय सदैव पुस्तकानां वार्तापत्राणां च सामग्री एव विश्वसनीया मन्यते। भवान् यदि तत्र दोषं प्राप्नोति, तत्र संशोधनं कर्तुम् इच्छति, किन्तु भवतः संशोधनस्य आधारः कः, तत्र पुस्तकानि एव आधाररूपेण स्वीकरणीयानि अथवा वार्तापत्राणि एव स्वीकरणीयानि। कस्यापि ब्लॉग दृष्ट्वा यदि भवान् तत्र परिवर्तनं कर्तुम् इच्छति तर्हि तत् साधु तत्र स्रोतः न भविष्यति। कथं प्रयोक्तव्यं, भवन्तः सर्वेपि जानन्ति एव यत् एकं जालस्थानं यद् भवति तस्य एकं तत्र संकेतः भवति, जालसंकेतः भवति। तर्हि सर्वेपि भवन्तः wikipedia.org इत्यस्य प्रयोगं कर्तुं शक्नुवन्ति, अथवा संस्कृत वेब पेज द्वारा यदि तत्र विकिपीडिया प्रयोगः करणीयश्चेत् sa.wikipedia.org इत्यस्य भवन्तः तत्र लेखं गूगल उपरि कुर्वन्ति चेत् तत् एतादृशम् एकं पृष्ठं भवतां पुरतः आगमिष्यति। अस्मिन् प्रायशः एतादृशम् एकं तत्र उपस्थापनं भवति यत्र लिख्यते हार्दं स्वागतम्। एतद् हार्दिकं स्वागतं करोति संस्कृत विकिपीडिया संपादक गणः। अतः भवतां संशोधनस्यापि कालान्तरे कश्चित् संपादक गणः तत्र अप्रूवल करोति, तस्य प्रामाणिकतां निश्चिनोति, पुनश्च तदनन्तरमेव तत्र सर्वेषां कृते तत् संशोधितं यदस्ति मेटेरियल् तत् उपस्थाप्यते। तर्हि संस्कृत विकिपीडियायां तव प्रवेशः महते आनन्दाय इति तत्र एतत् स्फूर्ततया आगच्छति। त्वया ज्ञातमेव यत् इयं विकिपीडिया तादृशानां सम्पादकानां सम्मिलितप्रयासेन निर्मायमाणः कश्चन विश्वकोशः। अत्र त्वया क्रियमाणानि योगदानानि जगति सर्वेषां वीक्षकाणाम् उपकाराय भवति। संस्कृत विकिपीडियायाः संवर्धन दृष्ट्या स्वीयः अभिप्रायः विचारमण्डपे लिख्यताम् इति विनम्रं निवेदनम्। संभाषण पृष्ठेषु स्वहस्ताक्षरम् अवश्यं योजयतु। हस्ताक्षर नियोजनाय एवं लिख्यताम् इति तत्र निर्देशः अस्ति। पृष्ठरक्षणस्य अनन्तरं हस्ताक्षरं स्वयमेव तत्र आगमिष्यति। नूतनतया संपादन कार्ये प्रविष्टवतः तव अधो निर्दिष्टानि पुटानि मार्गदर्शकानि भवेयुः इति भावयामः। विकिपीडिया कार्यं भवते आनन्दाय भवेदिति आशास्महे। भवतां संस्कृत विकिपीडिया संपादक गणः इति कश्चन सन्देशः तेषां पक्षतः बाय डिफॉल्ट उपस्थाप्यते। भवदर्थमेव इति न चिन्तनीयं, यः कोऽपि तत्र सम्पादकः अथवा अध्येता भवति तस्य कृते एतत् उपस्थापितं भवति। तत्र मुखपृष्ठे एव यथा मया उक्तमासीत् यत् बहूनि तत्र सौविध्यानि सन्ति, यथा शास्त्रीयलेखाः। भवान् किमपि शास्त्रीयलेखं पठितुम् इच्छति तर्हि तत्र अस्मिन् पक्षे भवान् भवति वा तत्र शास्त्रीयलेखस्य दर्शनं कर्तुं शक्नोति, पठनं कर्तुं शक्नोति। आधुनिकलेखं यदि पठितुम् इच्छति तर्हि अत्र नुदित्वा तदपि कर्तुं शक्यं। वार्ताः यदि न्यूस् भवति ज्ञातुम् इच्छति तर्हि अत्र पुनश्च ज्ञायते किं भवता इति एकं हेडिंग अपि अत्र अस्ति। तद्वारा संस्कृतनिमित्तं यद्यत् वैशिष्ट्यम् अस्ति अथवा भवतां तत्र दृष्टेः बहिः यदस्ति तस्य उपस्थापनम् अत्र क्रियते। पुनश्च अद्यतनं चित्रं किमपि यदि यत्र इतिहासे किमपि जातम् अस्मिन् दिने तर्हि तदपि अत्र एकं चित्रम् आगमिष्यति। पुनश्च सुभाषितमिति एकम् आगमिष्यति। अतः एतद् जालगृहे एतद् मुखपृष्ठे भवन्तः कतिचन तत्र ज्ञानांशान् प्राप्स्यन्ति।
अस्मिन् भवान् अथवा भवती कथम आत्मनः योगदानं कर्तुं शक्नोति? तत्र उच्यते अस्य विश्वकोशस्य सर्वमपि पुटं येन केनापि सम्पादयितुं शक्यम्, अतः धैर्येण सम्पाद्यताम्। कः अंशः परिष्कर्तुं संवर्धयितुं शक्यः इति परिशील्यताम्। उदाहरणम् अक्षराणि, व्याकरणं, शैली, विषयवर्धनम्, अनपेक्षितस्य अपसारणम् इत्यादीनि कार्याणि कर्तुं शक्यानि। नूतनानां विषयाणां योजनावसरे आकरः उल्लिख्यताम्, स्रोतः तस्य किमस्ति, रिसोर्स किमस्ति तद् लिख्यताम्। विवादास्पदेषु विषयेषु लेखस्य सम्भाषणपृष्ठे स्वीयः अभिप्रायः लिख्यताम्। स्मर्यतां यत् भवता विकिपीडिया व्यवस्था उल्लङ्घयितुम् अशक्या इति, यतः अत्र कृतानि सर्वाणि सम्पादनानि अनन्तरकाले प्रत्यावर्तयितुं, योजयितुं, परिष्कर्तुं च शक्यानि। विकिपीडिया अपरिपूर्णस्थितिम् अङ्गीकरोति। एतत् कंप्लीट नास्ति इति स्वयमेव विकिपीडिया जनाः घोषयन्ति। अतः अग्रे सर्यतां, लेखः लिख्यताम्। विकिपीडिया अन्तर्जाले उपलभ्यमानः उत्तमः विश्वकोशः यथा स्यात् तथा क्रियताम्। यथा अहम् उक्तवान् एव यत् एषा व्यवस्था नॉन प्रॉफिटेबल अस्ति, अतः दानद्वारा एतत् चलति। अतः दाननिमित्तमपि, संस्कृतदाननिमित्तमपि, संस्कृत विकिपीडिया इत्यस्य सहयोगार्थमपि अत्र आह्वानमस्ति। विकिपीडिया निःशुल्कम् उपलभ्यते, किन्तु इयं व्यवस्था दानानुदानैः एव चलति। अस्याः व्यवस्थायाः निर्वहणाय, संवर्धनाय साहाय्यं कर्तुम् उत्सुकाः वामभागे अर्थदानमित्यस्य सम्पर्कतन्तुम् उपयोक्तुम् अर्हन्ति। कथं भवन्तः इदानीं तत्र परिचयः, सम्पादनं, सशिक्षा इत्येतेषु सम्पादनं चित्वा सम्पादनं कर्तुं शक्नुवन्ति इत्यत्र कतिचन निर्देशाः सन्ति। पृष्ठसम्पादनविषयः पठ्यताम्, लेखनस्य संयोजनं, स्वरूपदानं च क्रियताम्, लेखेषु चित्राणि, श्रव्याणि च योज्यन्ताम्, विकिपीडियायाः अन्यैः लेखैः सह, अन्यैः जालपुटैः सह संयोजनं क्रियताम्, नूतनलेखः लिख्यताम्। तर्हि एक्सिस्टिंग यद् अस्ति तत्रापि संशोधनं भवितुमर्हति, नूतनं लेखनमपि भवन्तः कर्तुं शक्नुवन्ति। तर्हि नूतने लेखे लेखस्य आरम्भः कथं करणीयः इति ज्ञायताम्। तर्हि एतत् लिङ्क् यदि भवन्तः तत्र नोदनं कुर्वन्ति तर्हि ज्ञास्यन्ति यत् नूतनस्य लेखस्य आरम्भः कथं स्यात्। अपेक्षितलेखानाम् आवली दृश्यताम्। वस्तुतः नैके जनाः बहु किमपि तत्र अन्वेषणं कुर्वन्ति, किन्तु विकिपीडिया यदि तत्र केनापि न निर्मितं तर्हि तद्विषये किमपि नागमिष्यति। अतः येषां विषयाणां विशेषतया अन्वेषणं क्रियते जनैः, तेषां विषये तत्र सम्पादकगणः जानाति सॉफ्टवेयर द्वारा। अतः ते तादृशानाम् अपेक्षितलेखानाम् एकां सूचीं तत्र प्रस्तुवन्ति, यान् यदि भवन्तः लिखन्ति तर्हि तत्र अन्वेषकाः ये जनाः सन्ति, प्रयोक्तारः, ते लाभान्विताः भविष्यन्ति। काश्चन नीतयः सन्ति, तासां विषये अपि तत्र ज्ञातुं शक्नुवन्ति। सम्पादनस्य सोपानानि। तर्हि विकिपीडियायां विशिष्टानि कतिचन पृष्ठानि विहाय अन्यत्र सर्वत्रापि सम्पाद्यताम् इति लेखस्य उपरि दृश्यते। यत्र नोदनेन तस्य लेखस्य सम्पादनं कर्तुं शक्यम्। एषा सम्पादन व्यवस्था विकिपीडियायाः मूलभूत सौलभ्येषु अन्यतमा। सम्पादनं नाम कस्यचन पृष्ठस्य परिष्करणं, विषयवर्धनं वा। विषयवर्धनावसरे रेफरेंस, आकरः, स्रोतः यत्किमपि अस्ति तत् अवश्यं देयम्। म्यूट करोतु कृपया। पूर्णचंद्र, पूर्णचंद्र, एषः कदाचित् अन्यत्र व्यस्तः अस्ति। अहं शुक्लमहोदयं प्रार्थये सः एतस्य ध्वनिं म्यूट कुर्यात्। धन्यवाद। तर्हि सम्पादनाभ्यासाय प्रयोगपृष्ठं गत्वा सम्पाद्यताम् इत्यत्र नुदतु। एतत् सर्वं तत्र लिखितं भविष्यति। वस्तुतः प्रयोगं कृत्वा एव भवन्तः ज्ञातुं शक्ष्यन्ति यत् कथं विकिपीडिया इत्यत्र वयम् आत्मना योगदानं कर्तुं शक्नुमः। किन्तु अत्र योगदानात् पूर्वम् अस्माभिः एतत् ज्ञातव्यं यत् कश्चित् प्रयोक्ता भवति, कश्चित् निर्माता भवति। तर्हि आदौ प्रयोक्तृरूपेण अस्माभिः विकिपीडिया इत्यस्य प्रयोगः करणीयः। तत्र
ये अंशाः सन्ति, ये लेखाः सन्ति, तत् केषां कृते ते लिखिताः सन्ति इति भवतामेव तत्र दृष्टिः, भवत्सु एव दृष्टिं निधाय कश्चित् लेखकः कमपि लेखं लिखति। अतः भवन्तः तत्र यदि प्रयोक्तारः भवन्ति चेदेव एतस्य विकिपीडिया मञ्चस्य समुपयोगः अस्ति, एतस्य औचित्यम् अस्ति, सर्वेपि लेखकाः भवितुं नार्हन्ति इत्यपि स्पष्टमेव। अतः भवन्तः अधिकाधिकम् एतस्य उपयोगं कुर्वन्तु, येन संस्कृत विकिपीडिया इत्यस्य लोकप्रियता वर्धेत। पुनश्च यदा भवन्तः तत्र एतस्य प्रकृतिं ज्ञास्यन्ति तदानीं तदाधारेण भवन्तः अपि लेखान् लिखन्तु। बहुधा एषा समस्या भवति, अहं लेखं लिखितवान्, कुत्र प्रकाशयामि इति। तर्हि सर्वोत्तमः एषः एव मञ्चः अस्ति यत्र पणकमपि न व्ययीकृत्य भवन्तः आत्मनः विचारान्, आत्मनः अनुसन्धानलेखान् तत्र प्रसारयितुं शक्नुवन्ति। तर्हि कथं न सम्पाद्येत? प्रयोगपृष्ठस्य सम्पादनाय अत्र नुद्यतामिति यः निर्देशः अस्ति तत्र दर्शनदृष्ट्या मया अत्र उट्टङ्कितः। पुनश्च यत्किमपि लिखन्तु तत्र क्रीडायाः प्रथमतया यदा अस्माभिः तत्र सन्धानं क्रियते तर्हि सा क्रीडा एकदा अस्माभिः क्रीडयित्वा द्रष्टव्या। ततः परं सर्वेपि नियमाः अस्माकं बुद्धौ स्वतः आयान्ति इति यद् उदाहरणमस्ति तदेव उदाहरणम् अत्रापि सङ्घटते। अथ किं? तर्हि अधुना विकिपीडियायां योगदानाय ज्ञातव्याः प्रमुखाः अंशाः ज्ञाताः। अस्याः स्वशिक्षाविषये भवतः प्रतिपुष्टिः किं वर्तते, फीड्बैक् किं वर्तते? यत्किञ्चित् यदि सम्यक् न विवृतम् अथवा अत्र विद्यमानं किञ्चित् ज्ञातुम् इच्छन्ति तर्हि सम्भाषणपृष्ठे अवश्यं लिख्यताम्। अयि भो संस्कृतज्ञ, नूतनलेखः लिख्यतां, संस्कृतमातुः सेवा आरभ्यताम् इति आह्वानमस्ति संस्कृत विकिपीडिया पृष्ठतः भवतां सर्वेषां विद्यार्थिनां कृते। तर्हि वयं किं कर्तुं शक्नुमः? यथा अहम् उक्तवान् एव, SA इति संस्कृत इत्यस्य तत्र सङ्केताक्षरमस्ति। sa.wikipedia.org यदा भवन्तः तत्र टाइप कुर्वन्ति तर्हि तत्र उपरि कतिचन अंशाः आयान्ति। तेषु यदि लॉगिन् कर्तुं भवन्तः प्रवेशं कर्तुं तत्र नोदनं कुर्वन्ति तर्हि एतादृशम् एकं पेज् आगच्छति। अत्र भवति प्रविश्यताम्। तत्र यदि लिङ्क् क्लिक् क्रियते तर्हि तादृशम् एकं पेज् आगमिष्यति। तत्र भवन्तः आत्मनः पञ्जीकरणं कारयितुं शक्नुवन्ति। एतादृशरूपेण तद् भवति। लॉगिन् यदि भवान् आत्मानम् इच्छति तर्हि अहं प्रविष्टमेव तिष्ठेयं, कीप् मी लॉगिन्, तर्हि एवं रूपेण तत्र निर्देशाः भवन्ति। तदग्रे किमस्ति नाम भवन्तः कदाचित् लिपिविषये तत्र समस्यां प्राप्नुयुः। तर्हि संस्कृतस्य लिपि अथवा एतत् आङ्ग्लभाषायां यथा लिख्यते किन्तु देवनागरी लिप्या अस्माभिः द्रष्टुं शक्यते, सा व्यवस्था अपि अत्र अस्ति। तत्र पुनश्च एवं रूपेण यदा वयं रजिस्ट्रेशन् कुर्मः तर्हि अस्माकं तत्र एकं विकिपीडिया पेज् तेषां तत्र तेषां डेटाबेस् मध्ये अस्माकम् एकं पेज् अस्मन्नाम्ना निर्दिष्टं भवति। तर्हि प्रवेशः अभवत् इति कापि सूचना आगच्छति। भवन्तः तत्र प्रवेशम् अकृत्वापि तत्र लेखं पठितुं शक्नुवन्ति, प्रवेशं कृत्वापि लेखं पठितुं शक्नुवन्ति। ततः प्रवेशस्य रजिस्ट्रेशन् इत्यस्य अथवा पञ्जीकरणस्य तत्र पठनार्थम् अनिवार्यता नास्ति। अत्र भवन्तः तत्र सर्च् इत्यादिकं कर्तुं शक्नुवन्ति। पुनः यदि भवन्तः भाषापरिवर्तनं कर्तुम् इच्छन्ति तर्हि तदर्थमपि अत्र सौविध्यं भवति। अत्र ऐच्छिकं विषयमपि भवन्तः तत्र अन्वेष्टुं शक्नुवन्ति। यथा भो इत्यस्य भोपालः, भोजदेव, भो इत्यस्मात् कति शब्दाः भवितुम् अर्हन्ति, ते सर्वेपि शब्दाः सजेस्टिव् शब्दरूपेण आयान्ति। एतदेव आर्टिफिशियल् इंटेलिजेंस अस्ति यस्य प्रयोगः अत्र क्रियते। यथा मया उक्तमेव प्रवेशं विनापि अन्वेषणं शक्यं। किमर्थं? तर्हि स्वरुचिकरविषयस्य अन्वेषणं कर्तुम् अस्माभिः विकिपीडिया प्रयोक्तव्यं। स्वविषयसम्बद्धानां लेखानां ज्ञानं प्राप्तुम् एतस्य प्रयोगः। ऐच्छिकविषयः पूर्वस्मात् सिद्धः अस्ति उत न वा इति पुष्टिं कर्तुं भवन्तः एतस्य उपयोगं कर्तुं शक्नुवन्ति। नवीनलेखानां शीर्षकं निर्मातुं भवन्तः एतस्य उपयोगं कर्तुं शक्नुवन्ति। पुनश्च अन्विष्टलेखसम्बद्धानां लेखानाम् आवलिं
यथा योगसम्बद्ध कति लेखाः सन्ति, योगसम्बद्धाः कति लेखाः सन्ति तद्विषये भवन्तः तत्र अनुसन्धानं कर्तुं शक्नुवन्ति। यः लेखः नास्ति, उदाहरणार्थं राष्ट्रीय संस्कृत संस्थान भोपाल इति एकं तत्र हेडिंग अस्ति, किमपि शीर्षकम् अस्ति, तद् विकिपीडिया तत्र डेटाबेस् मध्ये नास्ति, अतः रक्तवर्णेन तस्य उपस्थापनं क्रियते येन भवन्तः ज्ञास्यन्ति यत् एतादृशः शीर्षकान्वितः लेखः अत्र नास्ति। अतः तादृशं लेखं भवन्तः सृष्टुं शक्नुवन्ति। पुनः यदि भवान् तत्र नुदति चेत् नूतनं तत्र शीर्षकम् आदाय भवान् एकं लेखं लेखितुं शक्नोति। इदानीं सृज्यताम् इति क्रिएट योर पेज। अतः यथा राष्ट्रीय संस्कृत संस्थानं भोपाल इत्यस्य विषये यदि भवान् लेखितुम् इच्छति तर्हि भवान् लेखितुं शक्नोति यत् बागसेवनिया इत्यस्मिन् स्थाने एषः परिसरः अस्ति, एतस्मिन् परिसरे एते एते विषयाः भवन्ति, एते अत्र शिक्षकाः सन्ति, एतावती संख्या अस्ति छात्राणाम्, अत्र विशेषतः काः काः क्रियाः क्रियन्ते, तद्विषये भवन्तः आत्मनः तत्र ज्ञानानुसारेण लेखितुं शक्नुवन्ति। तर्हि मम प्रयोग प्रश्नमिति भवतां तत्र यत् टेस्टिंग पेज अस्ति तत्र एतत् सर्वम् आगमिष्यति। एतस्य उद्देश्यं किमस्ति? प्रैक्टिस कर्तुं, जालस्थानस्य अभ्यासं कर्तुं भवान् अत्र उपयोगं कर्तुं शक्नुवन्ति। नवीन प्रयोग माध्यमेन स्वपृष्ठस्य दृश्यम् उत्कृष्टं कर्तुं शक्नोति। विकिपीडिया जालस्थानस्य लेखेषु अयोग्यं परिवर्तनं न्यूनं भवेत्, पुनश्च अनावश्यकानाम् अशुद्ध शीर्षकयुक्तानां लेखानां निर्माणं न्यूनं भवेत् इत्येतदर्थं तत्र पूर्वतः एव भवतां सन्नाहः स्यात् एकं टेस्टिंग पेज तैः उपस्थाप्यते। संशोधनं कथं कथं कर्तुं शक्नोति? चिन्तयतु, कस्मिंश्चित् लेखे छन्दांसि इति किमपि शब्दः, कश्चन शब्दः आगतः, तर्हि छन्दांसि अथवा छन्दांसि किं भविष्यति तद् भवान् परिवर्तनं कर्तुं शक्नोति, शुद्धं कर्तुं शक्नोति। भवान् यावत् जानाति तावत् भवान् संशोधनं कृतवान्, ततः अग्रे अन्यः कश्चित् यदा लेखं पठिष्यति सः यदि ज्ञातः अस्ति तर्हि सः इतोपि संशोधनं विधास्यति। अनेन क्रमेण एतत् सामाजिक सहकारितया कश्चन लेखः परिपूर्णः भविष्यति। कतिचन लेखः वस्तुतः परिपूर्णः अपि भवन्ति, तेषु संशोधनस्य अनुमतिः न दीयते अपि, सापि व्यवस्था विकिपीडिया जनैः क्रियते। यथा कालिदासस्य तीक्ष्णबुद्धिः इति किमपि कश्चन लिखितवान्। उदाहरणार्थं तत्र एकं चलच्चित्रम् अस्ति समस्याः, संस्कृत भाषया रचितम् एकं चलच्चित्रम् अस्ति, तस्य नाम किमस्ति? समस्याः। तर्हि यदा भवन्तः तस्य विकिपीडिया पेज पश्यन्ति तर्हि समस्या इति विलिख्य हकारं विलिख्य पुनः विसर्गः स्थापितः। किमर्थं? तत्र चलच्चित्रं तु निर्मितं, किन्तु तत्र तस्य आनुपूर्व्यां, तस्य वर्तन्यां, तस्य स्पेलिंग मध्ये तस्य शब्दलेखन समये दोषः कृतः अस्ति। अतः यः जानाति समस्याः इत्यत्र समस्या इति विलिख्य हकार परिवर्तकम् अथवा हकारात् परं विसर्गः न लेखनीयः, साक्षात् विसर्गः एव लेखनीयः, तर्हि सः तत्र संशोधनं कर्तुं शक्नोति। कर्मयोगी केजी जोशी महोदयः, तर्हि जोशी इत्यत्र मूर्धन्यषकारः अथवा तालव्यषकारः कीदृशः भविष्यति इति भवान् यत् जानाति तद् भवान् करोतु। भवतः परं यः लेखं पठिष्यति सः संशोधनं करिष्यति। देशभक्तिः इत्यत्र षकारे अकारः नास्ति, तर्हि अन्यः कश्चित् योजयति अथवा भवान् जानाति चेत् भवान् संशोधनं करोतु। तर्हि तत्र अक्षरगत दोषान्, व्याकरणगत दोषान्, पुनश्च विषयगत दोषान् भवन्तः परिमार्जयितुं शक्नुवन्ति। चलभाषाद्वारा कथं प्रयोगः स्यात्? तर्हि विकिपीडिया इदानीं कंप्यूटर द्वारा, लैपटॉप द्वारा तो उपयुज्यते एव, मोबाइल द्वारा अपि भवन्तः एतस्य ऐप् उपयुज्य तत्र प्रयोगं कर्तुम् अर्हन्ति। यूट्यूब सहकारिता कथं? यथा यूट्यूब इत्यस्य अत्र प्रसङ्गः आगतः। वस्तुतः अस्मिन् युगे कश्चनपि मञ्चः आत्मनि पर्याप्तः नास्ति। एतदर्थमेव तत्र अनेकेषां सामाजिक मंचानाम् अस्माभिः सकृत् उपयोगः क्रियते। उदाहरणार्थं भवन्तः इदानीं गूगल मीट इत्यस्य प्रयोगं कुर्वन्ति, किन्तु एतस्य रिकार्डिंग क्रियमाणम् अस्ति। तस्य प्रयोजनं किं? यत् किमपि अत्र जायमानम् अस्ति
तद् यूट्यूब् द्वारा भवन्तः कालान्तरे अथवा अन्येपि ये इदानीं तत्र उपलब्धाः न सन्ति ते तत्र कालान्तरे द्रष्टुं शक्नुयुः। फेस्बुक् द्वारा अपि तस्य कदाचित् प्रसारणं भवेत्। तर्हि प्रत्येकं मञ्चस्य किमपि आत्मनः मौलिकं वैशिष्ट्यं भवति, तच्च अन्यस्मिन् न भवति। तर्हि विकिपीडिया इत्यत्र भवन्तः पठितुं लेखितुम् उपयोगं कर्तुं शक्नुवन्ति। लेखनेपि भवन्तः तत्र यूनिकोड इत्यस्य उपयोगं कर्तुं शक्नुवन्ति, यतोहि अन्यत् यत् फॉन्ट् भवति लोकल फॉन्ट्स तदत्र कार्यं न करोति। तर्हि तस्य अति तत्र वक्तुम् आवश्यकता नास्ति, महती आवश्यकता नास्ति। भवन्तः तत् देवनागरी लिपिम् उपयुज्य यत् लिखन्ति तत्सर्वं यूनिकोड एव अस्ति तत्र सङ्गणकक्षेत्रे। ऑनलाइन यद् लिख्यते तत्सर्वं यूनिकोड एव भवति। तर्हि संस्कृत सिनेमा इति एकं भवन्तः प्रयोगं कर्तुं शक्नुवन्ति। साक्षात् गूगल उपरि यदि भवन्तः लिखन्ति अन्वेषणाय संस्कृत सिनेमा, तर्हि एकं पेज आगमिष्यति। यदि यद् भवद्भिः तत्र ज्ञातुम् इष्यते तद् विषये विकिपीडिया पेज निर्मितम् अस्ति, तर्हि विकिपीडिया पेज अवश्यं तत्र प्राथमिकेषु तत्र उत्तरेषु गूगल द्वारा उपस्थाप्यते। किमर्थं? तत्र यत् ज्ञानमस्ति तत् बहुधा प्रामाणिकम् अपि भवति प्रायशः, पुनश्च तत्र विशदतया अपि ज्ञानं दीयते। तर्हि संस्कृत सिनेमा यदि वयं तत्र टङ्कणं कुर्मः तर्हि तस्य विकिपीडिया पेज आगमिष्यति। विकिपीडिया पेज यदि वयं पश्यामः तर्हि संस्कृत सिनेमा किं, कीदृशं, कदारभ्य, किं किं मूवी तत्र अस्ति तत्सर्वम् आगच्छति। तत्र भवन्तः यदि क्लिक् कुर्वन्ति, यथा अत्र क्लिक् हियर् इति आदिशङ्कराचार्य फर्स्ट मूवी अस्ति, तर्हि तत्र भवन्तः यदि क्लिक् कुर्वन्ति तर्हि आदिशङ्कराचार्य विषये किमपि आगमिष्यति। यत् एतत् चलच्चित्रं कदा निर्मितं, केन निर्मितम्, अस्य पृष्ठभूमिः का, तत्सर्वम् आगच्छति। पुनश्च एतस्य चलच्चित्रस्य विषये यद्यत् मुख्यं ज्ञातव्यम् अस्ति तत्सर्वं तत्र ससन्दर्भम् अत्र अस्मिन् लेखे लेखकेन उपस्थापितम् अस्ति, येन सर्वेपि वयं लाभान्विताः भवेम। तर्हि एतावत् पर्यन्तं कति संस्कृत चलच्चित्राणि अभवन् इति सर्वमपि अस्मिन् पृष्ठे उट्टङ्कितं भवति। यत् 1983 अथवा 1983 तमे वर्षे आदिशङ्कराचार्य इति जीवी अय्यर महोदयेन निर्मितमासीत्। ततः 10 वर्षेभ्यः परं भगवद्गीता जीवी अय्यर महोदयेन निर्मितम्। एतद् उभयमपि तत्र जीवी अय्यर महोदयस्य निर्देशने निर्मितमस्ति। पुनश्च प्रियमानसम् इति 15,200 वर्षे आगतं। ततः परम् इष्ट इति 16,200 वर्षे। तर्हि एवं क्रमेण तत्र कति कति चलच्चित्राणि कस्मिन् कालखण्डे निर्मितानि, केन निर्मितानि तद्विषये सर्वम् एकं तत्र सङ्घटितं ज्ञानं, संरचितं ज्ञानं तत्र अत्र उपस्थाप्यते। पुनश्च यूट्यूब इत्यस्य विषये यदि वयं चर्चां कुर्मः तर्हि तत्र 25,200 वर्षे अप्रैल मासस्य 23 दिनाङ्के फर्स्ट यूट्यूब वीडियो अपलोडेड अभवत्। तर्हि एतावत् पर्यन्तं नाम यूट्यूब विषये तो भवन्तः एव अधिकं कदाचित् जानीयुः, यतोहि अद्यत्वे यत्र कुत्रापि काठिन्यं भवति सर्वोऽपि जनः प्रायशः यदि वीडियो द्वारा ज्ञातुम् इच्छति तर्हि यूट्यूब तस्य शरणमस्ति। अत्र नैके अंशाः तत्र वयं ज्ञातुं शक्नुमः। एकम् उदाहरणम् अत्र वदामि। यथा विकिपीडिया द्वारा अस्माभिः एतत् ज्ञातं यत् संस्कृत सिनेमा किं किम् अस्ति, किं किं तत्र चलच्चित्रं कदा निर्मितं, केन निर्मितम्, एतत् सर्वं तु ज्ञातं। किन्तु आदिशङ्कराचार्यः इति चलच्चित्रं यदि कश्चित् द्रष्टुम् इच्छति तर्हि तस्य यूट्यूब द्वारा एव सः उपयोगं कर्तुं शक्नोति। अतः यूट्यूब उपयुज्य वयं संस्कृत सिनेमा द्रष्टुं शक्नुमः। यूट्यूब उपयुज्य वयं संस्कृत कक्षाः द्रष्टुं शक्नुमः। यदि भवतां शिक्षकः यत् पाठयति तद् भवतां तत्र भवते वा न रोचते अथवा भवतां बुद्धौ नायाति तर्हि अन्यस्य शिक्षकस्य तत्र यूट्यूब वीडियो दृष्ट्वा भवन्तः भवत्यः तत्र ज्ञानं कर्तुं शक्नुवन्ति। पुनश्च नाम प्रायशः एकस्मिन् होरा मध्ये 300 तत्र होराणां तत्र विवरणं तत्र उपस्थाप्यते। अतः अस्मिन् नाम कालांशेऽपि प्रायशः 300 तत्र होरापर्यन्तं द्रष्टुं योग्यं तत्र दृश्यसामग्री तत्र अवाहरितम् अथवा उपस्थापितं जातम् अस्ति। पुनश्च
प्रायशः अस्मिन् विश्वे कोऽपि जनः यूट्यूब् द्वारा आत्मनः चैनल् निर्माय आत्मनः पार्श्वे यत् ज्ञानमस्ति तत् अन्येषां कृते उपायनी कर्तुं शक्नोति, येन अन्ये सर्वेपि जनाः तस्य शैलीम् आदाय तस्य विषयसामग्रीम् आदाय तत्र उपस्थापितुं शक्नुवन्ति। यूट्यूब् इत्यस्य प्रयोगः द्विधा शक्यते। एकं तु वीडियो निर्माय कश्चित् अपलोड् कर्तुं शक्नोति, द्वितीयं यदि सः तत्र अधिकजनैः अवलोक्यते तर्हि तस्य कृते एतत् सौविध्यमपि भवति यत् तेन यद् उपस्थाप्यते तत् प्रत्यक्षतया अपि जनाः लाइव टेलीकास्ट द्वारा द्रष्टुं शक्नुयुः। जल्दी आना, किसी का भरोसा नहीं, लोग डराते रहते हैं। तर्हि एवं रूपेण वयं यूट्यूब् इत्यस्य प्रयोगमपि कर्तुं शक्नुमः। एवं सारांशतः एतदेव मया वक्तव्यमस्ति यत् संस्कृत विकिपीडिया इत्यस्य प्रयोगः, इत्यस्य संवर्धनं संस्कृतज्ञानामेव दायित्वमस्ति। संस्कृत विकिपीडिया इत्यस्य यदि प्रयोगः अधिकतया भविष्यति तर्हि तत्र रचनाकारः अपि अधिकतया आयास्यन्ति। अतः भवतां विद्यार्थिनां कृते विशेषतया मया एतदेव तत्र प्रार्थ्यते यत् भवन्तः सर्वेपि अधिकाधिकं विकिपीडिया इत्यत्र यद्यदस्ति तस्य दर्शनं कुर्वन्तु। प्रायशः 10,000 लेखाः तत्र संस्कृत विकिपीडिया मध्ये सन्ति। अतः तेषां तत्र आपाततः यदा कदापि सर्फिंग समये भवन्तः दर्शनं कुर्वन्तु, येन तत्र उपस्थापितं यत् महत्वपूर्णं ज्ञानराशिः यः महत्वपूर्णः अस्ति सः भवद्भिः ज्ञास्यते। पुनश्च यूट्यूब् इत्यस्य प्रयोगमपि कुर्वन्तु, किन्तु तत्र रचनात्मकः प्रयोगः स्यात् यत्र शिक्षकैः अथवा विद्वद्भिः उपस्थापितं यदस्ति दृश्यं तद् भवन्तः दृष्ट्वा तत्र किं किं वैशिष्ट्यमस्ति तद् भवन्तः ज्ञातुं शक्नुवन्ति। संस्कृतमन्दिराणां विषये अथवा संस्कृत मठानां विषये, संस्कृतप्रकाशकानां विषये अथवा अन्येषां नूतनानां समसामयिकविषयाणां तत्र भवन्तः ज्ञानं प्राप्तुं शक्नुवन्ति। एवं रूपेण एतादृशः संस्कृत विकिपीडिया पुनश्च यूट्यूब् इत्यनयोः प्रयोगः भवितुं शक्यः इति मया सबुद्ध्या उपस्थापितुं यतितम्। इदानीम् अस्माकं ये निदेशक महोदयाः सन्ति तेषां तु तत्र विशेषज्ञता अस्ति एव। ते सर्वदापि मामपि तत्र प्रचोदयन्ति, मामपि तत्र ज्ञापयन्ति यत् अत्र अस्मिन् कथने किं किम् अत्र इतोपि योजयितुं शक्यम्। अतः तेषामपि मार्गदर्शनम् अस्माकं कृते इदानीं वा कालान्तरे वा भवेत् इत्युक्त्वा सवचोभिः विरमामि। सर्वेषां धन्यवादाः।